नमस्कार दोस्तों, स्वागत है आपका हमारे चैनल नीलकंठ ज्ञान में। प्रिय भक्तों, आज हम आपको शिव जी का जो मंत्र बताने जा रहे हैं, इस मंत्र के श्रवण मात्र से ही शिव जी आपसे अति प्रसन्न हो जाएंगे और आप पर अपनी कृपा बरसाते रहेंगे। इस मंत्र के श्रवण मात्र से ही आपके जीवन से भय, दुख, बीमारी, भूत पिशाच, दरिद्रता कौसों दूर चली जाएगी। आपके शत्रुओं का नाश होगा। उनकी इतनी हिम्मत भी नहीं हो पाएगी कि वह आपके सामने खड़े हो पाए। आपके जीवन में दिन दोगुनी रात चौगुनी तरक्की होती चली जाएगी। सफलता आपकी कदम चूमेगी। हर कंपटीशन में आप नंबर 1 आएंगे। आप जिस काम में भी हाथ डालेंगे वहां आपको 100% सक्सेस की प्राप्त होगी। आपको बस हमारे बताए गए मंत्र को अपने घर, दुकान या व्यापार पर मोबाइल फोन पर चला देना है और इसे पूरा 108 बार श्रवण करना है। मंत्रों का लाभ पूरा 108 बार श्रवण करने पर ही मिलता है। यदि आपको वीडियो पसंद आए तो कृपया करके इसे लाइक, शेयर और हमारे चैनल नीलकंठ ज्ञान को सब्सक्राइब जरूर करें। तो शुरू करते हैं। हर हर महादेव। शिव जी का महामंत्र इस प्रकार है। ओम तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ओम तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ओम तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ओम तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ओम तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ओम तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ओम तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ओम तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ओम तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ओम तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ओम तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ओम तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ओम तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्।
तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय
च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्।
ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि
महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि
तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ
तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय च धीमहि महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्।